मयि पाणिनिः गतकक्षायाम् अस्माभिः वर्णानां बाह्यप्रयत्नविषये अभ्यन्तरप्रयत्नविषये दृष्टं। स्पृष्ट, ईषत् स्पृष्ट, नेमस्पृष्ट, स्पृष्ट इत्यादीनां विचारः कृतः आसीत्। ततः षडाङ्गानां विचार, वेदानां यानि षडाङ्गानि भवन्ति तानि षडाङ्गानि अस्माभिः किञ्चित् किञ्चित् अधिकानि, तस्य किञ्चित् रेकॉर्डिंग आवश्यकं खलु? जायते। अस्तु। छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते ज्योतिषामयनं चक्षुः निरुक्तं श्रोत्रमुच्यते। गतकक्षायाम् अस्माभिः दृष्टं यदि कश्चन प्रश्नं कुर्यात् यः पुरुषार्थसिद्धेः यदि वेद एव कारणं वर्तते चेत् वेदाध्ययनेन एव पुरुषार्थः सिद्धेत। तत्र किमर्थं शिक्षाशास्त्रस्य आवश्यकता अथवा शिक्षाशास्त्रस्य किं प्रयोजनं, किमर्थं तस्य कृते उद्योगः अथवा उद्यमः अस्माभिः विधातव्यः इति चेत् तत्र एवं वेदश्रुतिवाक्यम् एवं वर्तते यत् ये ब्राह्मणाः वर्तन्ते, ब्रह्म विषय जिज्ञासा येषां कृते वर्तते अथवा धर्म विषय जिज्ञासा येषां विषय नाम येषां वर्तते, धर्म जिज्ञासमानानां प्रमाणं परमं श्रुतिः, श्रुति नाम वेद। तद्वत् ब्रह्म जिज्ञासमानानां प्रमाणं परमं श्रुतिः। तत्र धर्म जिज्ञासा वा भवेत् अथवा वेद जिज्ञासा वा भवेत्, ब्रह्म जिज्ञासा वा भवेत्, येषामेषां तद्वत् जिज्ञासा वर्तते, वेद जिज्ञासा ब्रह्म जिज्ञासा, तैः वेदः अवश्यम् अध्येतव्यः। किन्तु वेदः षडङ्गं विना अध्येतुं न शक्यते इति कृत्वा ब्राह्मणेन षडङ्गो वेद अध्येयः, अङ्गसहितः वेदः अध्येयः, किन्तु निष्कारण नाम निष्कारणम् अत्र अस्य विशिष्टं किमपि प्रयोजनं पुरुषार्थ अनेन न साध्यते। शिक्षाग्रन्थपठनेन पुरुषार्थसिद्धिर्भवति वा? न भवति। तत्र केवलं वेदस्य यः अर्थः, वेदे यः तस्य उच्चारणे या सार्थकता, त्या सार्थकता केवल शिक्षा अध्ययनेन लप्स्यते इति कृत्वा षडाङ्गानां किं प्रयोजनम् इति आशङ्कायाम् अधुना षडाङ्गविषये उच्यते। शिक्षा पादौ तु वेदस्य, हस्तः कल्प तथा चक्षुः ज्योतिषशास्त्रं, निरुक्तं श्रोत्रम् इति उच्यते। एतस्य विस्तारः अस्माभिः दृष्टः आसीत्। चत्वारः वेदाः पुनश्च षड् अङ्गानि इति कृत्वा दशतैः वर्तते। श्रुतेः अथवा वेदस्य इयं दशतैः वर्तते। तत्र वेदाङ्गेषु शिक्षाशास्त्रं तु अन्यतमत्वं भजति इति कृत्वा तैः अधुना विस्तारः कृतः। प्रथमं वर्तते शिक्षाशास्त्रं, छन्दशास्त्रं। छन्दशास्त्रं वेदस्य पादौ उच्यते। कस्मात्? छन्दः विना वेदस्य ऋचा तस्य गतिर्न संभवति। ऋचायाः अथवा ऋचः गतिर्न संभवति इति कृत्वा छन्दशास्त्रमेव वेदस्य, वेदपुरुषस्य पादः इति उक्तम्। ततः हस्तौ, हस्तेन विना कार्यं न सिद्ध्यति। कार्यं करणीयं चेत् हस्तः आवश्यकः भवति। चेत् वेदपुरुषस्य हस्तः कः इति चेत् तत्र कल्पः, कल्पग्रन्थः यः वर्तते, कल्पग्रन्थेन सर्वं यज्ञादिकार्यं समाप्तिं गच्छति। यदि कल्पग्रन्थः एव न भवति चेत् तत्र कीदृशं वेदी इत्यादिकं कथं निर्मातव्यं तद् न शक्यते इति कृत्वा कल्पग्रन्थः आवश्यकः भवति। पाणिर्विना यथा कार्यं न सिद्ध्यति तथा कल्पं विना वेदादिकार्यं न सिद्ध्यति इत्यर्थः। ज्योतिषाम् अयनं चक्षुः, ज्योतिषशास्त्रम् इति चक्षु वर्तते वेदपुरुषस्य। नाम किं? ज्योतिषशास्त्रं वेदस्य चक्षुः इति किमर्थम् उच्यते? यथा चक्षुर्विना
सर्वम् अन्धवद् भवति, कार्यं न सिद्ध्यति, यत्र गन्तव्यं तत्र गन्तुं न पारयामः इति कृत्वा अन्यत्रं तु आवश्यकः भवति। वेदस्य फलं प्राप्तुम् इच्छामश्चेत् वेदः यथा समयं भवेत्, यथा कालं भवेत्, यथा शक्ति भवेत्। तस्य कृते ग्रहस्य, नक्षत्रस्य, वारस्य एतेषां सर्वेषां पञ्चाङ्गानां ज्ञानम् आवश्यकं भवति। ग्रह, वार, नक्षत्र इत्यादिकं सर्वं तस्य ज्ञानं केन सम्भवति? ज्योतिषशास्त्रेण एव सम्भवति इति कृत्वा ज्योतिषशास्त्रं वेदस्य चक्षुः। अस्तु, ज्योतिषशास्त्रम् अभूत्। ततः अनन्तरम् आयाति निरुक्तं। निरुक्तं वेदस्य श्रोत्रं भवति, कर्णः भवति। यथा कर्णं विना वयं श्रोतुं न पारयामः, तद्वत् अत्रापि वयं निमिषमेकम् अधुना श्रोत्रं निरुक्तम् एव श्रोत्रम् इति उच्यते। श्रोत्रं विना श्रोतुं न पारयामः, तद्वत् अस्य ग्रन्थस्य निरुक्तग्रन्थस्य प्रयोजनं किं भवति? निरुक्तेन वर्णानां सिद्धिर्भवति। नाम तत्र व्युत्पत्ति कथं करणीयम्? अश्व इति शब्दः वर्तते। अश्वशब्दस्य व्युत्पत्तिः कथं भवति? अश्नाति मार्गम् इति कृत्वा तस्य नाम अश्वम् इति भवति। तुरगः, तुरगः कथं? तस्य नाम तुरगं कथं सिद्ध्यति इति तुरग इति शब्दस्य अर्थं यदि ज्ञातुम् इच्छामश्चेत् तुरगस्य व्युत्पत्तिं निरुक्तग्रन्थे उच्यते। तुरम् अथवा तुरसा गच्छति इति तुरगः नाम यः वेगेन धावति इति अर्थः। तद्वत् सर्वेषां वर्णानां व्युत्पत्ति यदि द्रष्टव्या चेत् तस्य कृते निरुक्तग्रन्थस्य आवश्यकता भवति। एवं निरुक्तग्रन्थः तत्र साहाय्यं विददाति इति कृत्वा निरुक्तः एव तत्र श्रोत्रम् इति उच्यते, कर्णम् इति उच्यते, कर्णम् इति उच्यते। अस्य अस्माभिः दृष्टं। तथा अवशिष्यते शिक्षा। यद्वयम् अधुना पाणिनीयशिक्षां पठामः तस्य स्थानं किं वर्तते? नासिका। वेदस्य घ्राणं, वेदपुरुषस्य घ्राणं किं वर्तते? नासिका किं वर्तते इति चेत् शिक्षाग्रन्थः। शिक्षा वेदस्य घ्राणं नाम किं? तस्याः अपुरस्कारेण वर्णनिष्पत्तिरूपः गन्धः न गृह्येत। यः वेद पाठकः वर्तते यदि सः शिक्षाग्रन्थं न पठति चेत् वर्णनिष्पत्तिरूपः गन्धः, अधुना अत्र कः समासः इत्यादिकं भवन्तः एव अवगच्छन्तु। वर्णानां निष्पत्ति, वर्णनिष्पत्तिः, वर्णनिष्पत्तिरूपः एव गन्धः। सः गन्धः वेदपाठकैः न गृह्येत। कदा? यदा ते शिक्षाशास्त्रं न पठन्ति। शिक्षाशास्त्र पठनानन्तरम् एव शब्दस्य साधु उच्चारणं ते जानीयात् इति कृत्वा शिक्षाग्रन्थः आवश्यकः। ततः भवति व्याकरणम्। व्याकरणस्य स्थानं किम् उच्यते? व्याकरणस्य स्थानं वर्तते मुखम्। यथा मुखं दृष्ट्वा एव प्रसन्नता इत्यादिकं सर्वं लभते, तथा व्याकरणं दृष्ट्वा एव प्रसन्नता लभते खलु? विपरीतं वर्तते। व्याकरणं सर्वेषां कृते प्रसन्नतां न जनयति। यद्यपि कौमुदी इति उच्यते तथापि तस्य प्रसन्नता केचन नाम केषाञ्चित् साधकानां कृते अथवा कैश्चित् साधकानां कृते एव भवति। अस्तु, मुखम् इति उक्तं। तत् कथं मुखम् इति चेत् उच्यते व्याकरणं च वेदस्य मुखं, तद्विना किं कथम् उच्येत? नाम अत्र मुखं किमर्थम्? अस्य किञ्चित् विवरणम् एवं प्रदत्तं। मुखं विना शब्द उच्चारणम् एव न भवेत् इति कृत्वा अत्र व्याकरणं मुखम् इति रूपकेन अत्र अयं व्याकरणस्य महिमा, सर्वेषां षडङ्गानां महिमा अत्र प्रतिपादितः। तस्मात् दट्स् व्हाई साङ्गं अङ्गेन सहितं नाम षडाङ्गानि अङ्गैः सहितं वेदम् अधीत्य एव ब्रह्मलोके महीयते। वेदपाठकः ब्रह्मलोके महीयते। कदा?
यदा सः वेदम अधीते, किंतु केवलं वेदम अधीत्य सः ब्रह्मलोके न महीयते। वेदम अध्येतव्यः, वेदः अध्येतव्यः चेत् पूर्वं सः सांगम नाम षडांगानां ज्ञानं भवेत्, तदा एव तस्य ब्रह्मलोके महिमा भवति, अन्यथा न। निरंगस्य हि न स्वरूप लाभः। यः निरंगम वेदम अधीते सः भारवाह भवति, सः उच्यते गर्दभः भवति इति उच्यते। नाम यः अर्थमेव न जानाति, यः उच्चारणमेव न जानाति, तथापि प्रयासं कुरुते, सः केवलं भारवाह इति शब्देन अत्र उच्यते। अस्तु, अधुना एतत् सर्वं जातम्। अधुना विषयः एवं वर्तते, मन्त्राणाम् उच्चारणं कुर्मः। मंत्राणाम् उच्चारण काले तत्र उदात्त अनुदात्त स्वरित इत्यादयः स्वराः भवन्ति, तद् ज्ञातव्यम्। पूर्वम् एतत् पश्यन्तु, अत्र हस्तः प्रदत्त एव, तत्र अपि ज्ञातुं शक्यते। एरो यूस् करोमि। अंगुष्ठः, अयम् अंगुष्ठः वर्तते। तर्जनी, तर्जनी इत्यस्य कृते एकः अपरः शब्दः अपि अत्र अत्र उपयोगितः अथवा उपयुक्तः शब्दः वर्तते, प्रदेशिनी। प्रदेशिनी, तर्जनी, index finger is also called as pradeshini. That word will be used here, pradeshini. Madhyama, middle finger, anamika, ring finger, and kanishthika अथवा कनिष्ठा, little finger. So thumb, index finger, middle finger, ring finger, little finger. And the Sanskrit names are अंगुष्ठः, अंगुष्ठा, ये तो हिंदी शब्द दिया है, अंगुष्ठः, तर्जनी अथवा प्रदेशिनी, मध्यमा मिडल फिंगर, अनामिका and kanishthika. So this anamika and kanishthika is very well known now. Why? There is one shloka, pura kavinam ganana prasange kanishthika adhishthita kalidasah. So now they started counting who is the great poet in this world, and they put Kalidas's name in the middle finger, in the little finger. And they were thinking, who will be next? Then they did not get any, they did not find any poet who will be more than Kalidas or like compared with Kalidas. So Anamika, Anamika means na namika iti Anamika. In similar way, there was no poet such as Kalidas. Then the Anamika, जिसके जैसा नाम ही नहीं है, वो अनामिका सार्थवती बभूवः. What was that shloka? पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः अद्यापि तत्तुल्य कवेर भावात्. अद्यापि, इवन नाउ, तत्तुल्य कवेर भावात्, कालिदास तुल्य कवेर भावात् अनामिका सार्थवती बभूव. नामिका मतलब जिसका नाम है, अनामिका मतलब जिसको नाम ही नहीं है, इसलिए वो अनामिका नाम से ही सार्थक हो गई, ऐसा उसका अर्थ। ठीक है, तो कनिष्ठिका is little अथवा कनिष्ठा, another word. Okay, now let's see how the udatta, anudattva and swarita works. उदात्तमाख्याति वृषंगुलीनां प्रदेशिनी मूल निविष्ट मूर्धा उपांत मध्ये स्वरितं धृतं च कनिष्ठिकायामनुदात्तमेव. उदात्तमाख्याति वृषंगुलीनां. So this is the श्लोक. अंगुलीनां वृषः, वृषः अत्र वृषः नाम अंगुष्ठः. ओके, अंगुलीनां वृषः प्रदेशिनी मूल निविष्ट मूर्धा उदात्तम. अभी उदात्त किसको कहा जाएगा, अनुदात्त किसको कहा जाएगा और स्वरित किसको कहा जाएगा, वो बोल रहे हैं. ठीक है, यदा वयं प्रदेशिनी या वर्तते खलु, प्रदेशिनी नाम तर्जनी. यदा वयं तर्जनीम् अंगुष्ठः यदा तर्जन्याः मूले स्थाप्यते, अयं मूलभागः, तस्य प्रदर्शिन्याः मूलभागे निविष्टः अंगुष्ठः वृषः. अत्र वृषः नाम अंगुष्ठः, सः उदात्तत्व, सः स्वरः उदात्त स्वरः इति अर्थः. मतलब जब भी वर्ण में, जब भी हमें उदात्त स्वर बोलना है, हम ऐसा अंगुष्ठ रखेंगे.
ठीक है। दूसरा सेकंड लाइन इज सामवेद नामात्र प्रदत्तम एव अन्वयः प्रदत्तः उपांत मध्ये धृतं च स्वरितम। स्वरितम स्वरितम नाम किम? स्वरितस्य व्याख्या क्रियते। स्वरितम नाम किम? यस्य वर्णस्य उपरि किं दीयते? किंचित् रेखा वर्तते, तस्य रेखा वर्तते, हाँ, तस्य नाम स्वरितस्वर। स स्वरितः स्वरः कथं प्रदर्श्यते? उच्यते उपांत मध्ये च स्वरितम नाम यदा सः अंगुष्टः उपांत्य, उपांत्य नाम अनामिका, सेकंड लास्ट, सो अनामिका, अनामिका, यदा अंगुष्टः अनामिकाया मूलभागे निविष्टः भवति तदा तस्य स्वरितम इति अर्थः। एवं जातम्। सो वी हैव सीन उदात्त as well as स्वरित इति जातम्। ततः कनिष्ठिकायाम् अनुदात्त एव आख्याति। यदा वयं कनिष्ठिकायाः मूले अयं स्थापयामः अंगुष्ठः तदा सः स्वरितः भवति। तो तर्जनी उदात्त, अनामिका स्वरित and कनिष्ठिका अनुदात्त इति स्वरत्रयं जातम्। अधुना अत्र पुनः एकवारं पश्यामः। अंगुलीनां वृषः प्रदर्शिनी मूल निविष्ट मूर्धा उदात्तम्, तस्यैव अर्थः अत्र अधः क्रियते। सामवेद रुचाम् उच्चारणेन साकम् अंगुष्ठः कार्यकारी भवति। अंगुष्ठः मुख्यः भवति यदा वेदानाम् उच्चारणं कुर्मः, सामवेदो वा भवेत् अन्यदपि। तत्कथम् उच्यते श्रूयताम्। प्रदर्शिन्याः नाम तर्जन्याः मूले निविष्टः स्थापितः मूर्धा अग्रभागः। अग्रभागः यस्य, कस्य अग्रभागः? अस्य अग्रभागः। तद्वत् एवं एवं अथवा एवं चेत् प्रदर्शिन्याः मूले नाम अयम् अग्रभागः, अस्य अग्रभागः यदा तर्जन्याः मूले स्थाप्यते चेत् सः स्वरः भवति उदात्त। अत्र एकः तकारः मिसिंग वर्तते। अस्तु, ततः भवति उपान्ते अनामिका मूले निविष्टः मूर्धा अंगुष्ठः स्वरितम्। यदा उपान्त मध्ये, उपान्त नाम अयम् अन्तिमः, तस्य उपान्त नाम सेकेंड लास्ट अनामिका, तस्य मूले यदा अंगुष्ठस्य अग्रभागः मूर्धाभागः निविष्टः भवति तदा सः स्वरितः इत्यर्थः। तृतीया पंक्ति अत्र मया वस्तुतः अत्र प्रयोक्तव्या आसीत्। कनिष्ठिकायाम् अनुदात्तमेव आख्याति। सो कनिष्ठिका मध्ये यदा अत्र स्थापयामः अंगुष्ठस्य अग्रभागः तदा सः अनुदात्तस्वर। अधुना तत्र अत्र मया तच्चिह्नम् इत्यादिकं न दातुं पारयामि, किन्तु अस्य कृते वयम् एकं मन्त्रं पुस्तके यथा दत्तः वर्तते तस्य चिह्नद्वारा दर्शयामि कथम् उच्चारयामः, कत्र तत्र अंगुष्ठस्य प्रयोगः भवेत् इति। अग्रिमम् अपि श्लोकं पठामः। उदात्तम् उदात्तं प्रदर्शिनीं विद्यात् प्रचयो मध्यतोऽङ्गुलिं निहतं तु कनिष्ठिक्यां स्वरितोपकनिष्ठिकाम्। अंगुलीनां वृषः, एतत् जातं खलु? ओ, अत्र अन्वयः मिसिंग वर्तते। अत्र अन्वयः स्थापनीयः। अस्तु, अत्र साक्षात् अत्र गच्छामः। तथा मध्ये नाम अधुना किम् अवशिष्यते? तर्जनी जाता, अनामिका जाता, कनिष्ठिका जाता। अधुना अवशिष्टः अंगुष्ठः कः? मध्यमा, मध्यमा अवशिष्टा। तस्य विषये किम् उच्यते? मध्यमाङ्गुलिमूले यदा वयम् अंगुष्ठं स्थापयामः तदा सः स्वरः प्रचयः इति उच्यते। प्रचयः नाम अयं स्वरः किंचित उच्च स्वरः भवति। ऊंचा स्वर इसको बोला जाता है। जैसे कि ए, अग्नि में वो रे में आने वाला जो ए होता है वो प्रचय स्वर होता है। एक श्रुति स्वरम आह।
कनिष्ठिकायां तन्मूले निविष्टमूर्धा सो उदात्तमेव सूचयति। कनिष्ठिका के मूल में जो रखा जाता है उसको उदात्त अनुदात्त बोला जाता है। तदित्थम प्रदर्शिनीम उदात्तम समरी दे आर डूइंग प्रदर्शिनीम उदात्तम मध्यतोंगुलिम मध्यतोंगुलिम नाम मध्यमाम यदि स्थापयामः चेत् प्रचयः कनिष्ठिकां स्थापयामश्चेत् सह कनिष्ठिका वो क्या होगा दत्त कनिष्ठिकायाम अनुदात्तः एंड रूपान्त्य नाम सेकंड लास्ट स्वरित स्वरित अस्तु अधुना मन्त्रसहितं वयं पठामः। एतद् दृश्यते खलु? आम् अत्र प्रदत्तम् एतत् सर्वं तैः प्रदत्तम् एतावता अस्माभिः पठितम्। अधुना अग्निमीळे इति उदाहरणं वर्तते। अग्निमीळे तत्र अ इति अनुदात्तस्वरस्य उच्चारणक्षणे तत्र कनिष्ठिकामूले अंगुष्ठाग्रभागः निवेशनीयम्। अग्नि अ इति स्वरः वर्तते। सः स्वरः कीदृशः स्वरः वर्तते? अनुदात्त स्वरः वर्तते। अनुदात्त नाम किं? यस्य अधोभागे तत् साइन प्रदत्तम वर्तते। वर्टिकल एंड ये लाइन इसको क्या बोलते हैं? हॉरिजॉन्टल होगा सर। हॉरिजॉन्टल हॉरिजॉन्टल लाइन एंड दिस वन इज वर्टिकल वर्टिकल लाइन। तो जब हॉरिजॉन्टल लाइन आएगी तो उसको अनुदात्त बोलेंगे। इतना क्लियर? सो कि अनुदात्तस्य उच्चारण क्षणे कनिष्ठिका मूले अंगुष्ठाग्रभागः निवेशनीयः। So when we will pronounce we have to put our angushta like this. Agnimire, we will start with this. Then agre agni gni इत्यत्र एकारः स्वरः वर्तते। सः स्वरः स्वरितो वर्तते। स्वरितो नाम यस्य साइन एव न भवति, सरलं भवति चेत् अग्नि अग्नि एवं उच्चारयामः। अग्नि जातम्। इ इति उदात्तस्य सॉरी इति न उदात्त इति न किं मया स्वरितम् उक्तं वा पूर्वं? स्वरितं न इ इति यत्र साइन एव न भवति सः स्वरः उदात्तो भवति। स्वरितस्य कृते तथा अनुदात्तस्य कृते साइन भवति। स्वरितस्य कृते वर्टिकल लाइन एंड अनुदात्तस्य कृते हॉरिजॉन्टल लाइन इति ज्ञातव्यम्। इ इति उदात्तस्य उच्चारणे तर्जनी मूले इ इति स्वरित उच्चारणे सॉरी तर्जनी मूले अत्र कॉमा वर्तते। सो अग्नि अग्नि तर्जनी क्षम्यताम् अग्नि इति भवेत्। तर्जनी मूलं न, दिस इज तर्जनी। अग्नि एवं भविष्यति। So excuse me. So whenever we're chanting the mantra of the Samveda, it should be like this. It is not always. In some paramparas they use hand. In some paramparas they direct mission. You will not find the hasta chalana because it is a little bit difficult. Na? So they show the udattattva, anudattattva and swaritatva through voice only. How? Agnimire purohitam, that anudattattvam, udattattvam they will show through voice. They will not use hand. So there are two kinds of parampara. There is hastavaranam, they will do hasta chalanam, and there is one parampara, they will not use the hasta, they will directly show through their chanting. E agnimi, there is a e dhatu, e swara. So that e swara is swarita, तस्य उच्चारणे अनामिकायाः मूले तत्र किं भवेत्? अंगुष्ठः भवेत् इत्यर्थः। ततः मीळे रे इत्यत्र ए इति स्वरः भवति। ए इति प्रचयस्य उच्चारणे मध्यमायाः मूले नाम अंगुष्ठ निवेशः भवति। सो अग्नि नि रे दृश्यते खलु? अग्नि नि रे एवं उच्चार।
जातम् अंगुष्ठ इयं सामगायने हस्तप्रयोगसरणिः सामगायनवेलायाम् एवं हस्तप्रयोगसरणिः प्रदत्त अधुना किञ्चित् अग्रिमः श्लोकः वर्तते अन्तो समयः निमेषद्वयमेव अस्तु साधयामि अन्तोदात्तमाद्युदात्तम् उदात्तमनुदात्तं नीचस्वरितं मध्योदात्तं स्वरितं द्युदात्तं त्र्युदात्तमिति नवपञ्चशय्या उदात्तमाद्युदात्तमुदात्तम् अनुदात्तं नीचस्वरितम् अस्य नामकः छन्दः अहं पश्यामि पूर्वम् अनन्तरं वदिष्यामि किञ्चित् तत्र नाम विषमस्वरः विषमश्छन्दः वर्तते अयं पादे प्रत्येकस्मिन् पादे नाक्षरं नाम समानाक्षरं उदात्तम् ओके अन्त उदात्तम् आदि उदात्तम् उदात्तम् अनुदात्तम् नीचस्वरित स्वरितम् द्युदात्तम त्रियुदात्तम 9 काउंट हो गए अंत उदात्तम 1 हाँ आदि उदात्तम 2 उदात्त 3 अनुदात्त 4 और नीच स्वरितम 5 मध्योदात्तम 6 स्वरितम 7 उदात्तम द्वि उदात्तम नाम द्युदात्तम और त्रियुदात्तम ऐसे 9 उन्होंने की तो इसका हर एक को उदाहरण देंगे वो अभी हाँ उदात्त इसका कोई साइन नहीं होता है ना तो यहाँ एक पंक्ति दे रहे हैं अग्नि सोम प्रभो वीर्यम हविषा स्वर बृहस्पति रिंगा बृहस्पति अत्र तैः नवानामपि एतेषां स्वरविचितिः यथा प्रदर्श्यते प्रत्येकस्मिन् पदे तत्र अधुना अंतोदात्तत्वं दृष्टम उदात्तत्व का कोई साइन नहीं होता तो अग्नि इसमें दिया गया जो ई है वो क्या है उदात्त ओके अंतोदात्त दूसरा आता है आदि उदात्त उदात्त मतलब जिसका कोई साइन नहीं होता तो सोम इसमें क्या आया सो आने वाला ओ ये क्या है उदात्त स्वर है आदि उदात्त अग्नि इत्यत्र अंत उदात्त स्वर है सोम इत्यत्र आदि उदात्त स्वर है केवल उदात्त है हाँ अंत भी नहीं आदि भी नहीं इसमें कुछ नहीं कहा जा सकता तीसरा है वो इत्यत्र अनुदात्त स्वर है